शतमेव जयनां भवति युवति दीर्घमायुः। ॐ नमो नमो विघ्नहरिष्ठाय विघ्नहरिष्ठाय आयुर्वृद्ध्यर्थं वृद्ध्यर्थेन ज्ञानसम्पूर्ण वृद्ध्यर्थं महादेवकटाक्षं महाद्भुतेन अद्भुतम् अनन्तकोटिपुण्यानां पुण्यानां पवित्रसङ्कल्पकार्य परिपूर्ण सिद्धिरस्तु सिद्धिरस्तु निर्विघ्नेन मनोवाञ्छा फलसिद्धिरस्तु। ॐ शतमानं भवति शतायुः पुरुषशतेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठति। चक्षु सुनन्दनपञ्चाक्षे प्रभवान्विताशाखायाम् आपस्तम्भसूत्रः वामदेवप्रवरा आपस्तत्वमिन्द्रो देवता चित्रं द्रविणं ग्रीष्मऋतुः कृष्णप्रसादाचार्यः अहम्बो अभिवादये। कृष्णाचार्यः अहम्बो अभिवादये। कृष्णाचार्यः अहम्बो अभिवादये। ईश्वराचार्यः अहम्बो अभिवादये। तत्र जयतीताचार्यः अहम्बो अभिवादये। सूरचार्यः अहम्बो अभिवादये। मनदीपचार्यः अहम्बो अभिवादये। गणेशाचार्यः अहम्बो अभिवादये। श्रीशर्वाचार्यः अहम्बो अभिवादये। सिद्धिगौरी चिरन्मय आचार्य अहम्बो अभिवादये। रेवण्ण संपत् शर्मन्नामधेयस्य अहम्बो अभिवादये।